हरि ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्महीं लक्ष्मीं जातवेदो महावहा तां महावहाजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानम् श्वपूर्वां व्रतमध्यामस्तिनादप्रबोदिनीं श्रियं देवीमुपह्वये देवी जुषतां कां सोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्मये भासां यशस्सा ज्वलन्तीं श्रियं लोके देवजुष्टा मुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे आदित्यवर्णे तपसोदिजातो वनस्पतिस्तवरुक्षोत्तविल्वः तस्य पलाधित दन्तु मायान्तरायाश्च अलक्ष्मीम् उपैतु मां देवसकीर्तिश्च मणिन प्रादुर्भूतोऽस्मिरा निर्णुत निर्णुदमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुस्तां करीषिणीं ईश्वरीं सर्वभूतानां तामि गोपष्मये श्रियं मनसत्काममाकृतिं वाचः सत्यमशीमहि पशूनाकुं रूपमन्नस्य महि यथा गर्दमेन प्रजाभूधा मयि सम्भव गर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी आपसृजन्तः सिद्धानि चिक्ली तव गृहे निच देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिम् कलां पद्ममालिनीं चन्द्रां इरण्मयीं लक्ष्मीं जातवेदो महावहा आर्द्रां यः करिणीं यस्तिं सुवर्णां हेममालिनीं सूर्यां इरण्मयीं लक्ष्मीं जातवेदो महावाहा वेदो लक्ष्मी लक्ष्मीमनपगामिनी यस्यां हिरण्यम् विन्देहम् कामश्वं पुरुषानहम् यस्यचित्प्रयतो भूत्वा जुहुयादाज्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततञ्जपेत् आनन्दः कर्तमश्चैव चिक्लीदयितविश्रुताः अशयस्ते पयःपुत्रा स्वयं देवता पद्मानने पद्मभूरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व सौख्यं लभाम्यहम् अश्वधायि च गोधायि धनधायि महाधने धनं मेजुषतां देवीं सर्वकामा च देहि मे पुत्रपौत्रधनं धान्यम् अस्ति स्वाधिगवेरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्दां लक्ष्मीमीश सर्वाभां श्रीमहालक्ष्मीमुपास्मये धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसु धनमिन्द्रो बृहस्वतिर्वरुणं धनमश्नुते वैनतेयसोमं बिब सोमं बिबतु रुद्रः सोमं धनस्य सोमिनो मयि यं ददातु सोमिनि न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानांसूक्त जपेत् सदा वरुषन्तु ते भावो अप्रस्य विद्युतः रोहन्तु जहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मयि सन्निधत्त्वा या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी भम्भीरावर्तनाभिस्थनपरनमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्थिव्यैर्गजेन्द्रै मणिगणकचितैः स्नापिता हेमकुम्भै नित्यं सा पद्महस्तां मम वसतु गृहे सर्वमाङ्गल्ययुक्तां लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपां पुराम् मन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीसरस्वती श्रीर्लक्ष्मीर्वरलक्ष्मीर्च प्रसन्ना भव सर्वदा वराङ्कुशौ पाशमभीतिमुद्रां करेर्वहन्तीं कमलासनस्थाम् बालार्ककोटिप्रतिभां त्रिनेत्रां भजेहमत्यां जगदीश्वरीं ताम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्रयम्भके गौरी ते वे जदी विष्णु पद में जदी तन्नो लक्ष्मी प्रचोदया